तादृशं खादितवान् किम्? पाठशालायाः लोकयानं शीघ्रमेव आगच्छति। खादतु भोः। आम्, खादितवान् मातः। एतस्यां परीक्षायां सर्वप्रथमः भविष्यामि चेत् विश्वविद्यालयस्य प्रवेशः सुलभः भविष्यति। स्कालर्शिप् धनम् अपि प्राप्नोमि। भवान् तु सर्वदा पठन् अस्ति। निश्चयेन सम्यक् लिखति। निश्चयेन स्कालर्शिप् अपि प्राप्नोति। मम वर्गे तु 6 बालकाः सर्वदा चलनं कुर्वन्ति। चलनम्? आम्, चलनं, चीटिंग कुर्वन्ति। प्रायः तेषु एकः स्कालर्शिप् प्राप्नोति। किन्तु परीक्षा समये कथं चलनं कुर्वन्ति? ते कथञ्चित् पूर्वमेव प्रश्नपत्रं प्राप्नुवन्ति। एवं। चिन्ता मास्तु, भगवान् अस्ति। निश्चयेन भवान् स्कालर्शिप् प्राप्नोति। पश्यामः। अधुना गच्छामि। शुभं भवतु। हे भगवन्, मम पुत्रस्य साहाय्यं करोतु। सः सर्वदा सम्यक् पठति, किन्तु एते बालकाः चलनं कुर्वन्ति। अतः सर्वासु परीक्षासु सः द्वितीयस्थानं वा तृतीयस्थानं वा एव प्राप्नोति। एषा परीक्षा तु मुख्या। सः प्रथमस्थाने आगच्छेत्। कृपया तस्य साहाय्यं करोतु। अस्तु, समयः अतीतः। पाकं करणीयम्। किं करवाणि? सर्वान् शाकान् योजयित्वा पुलाव् करोमि, दालमपि करोमि। भगवन्तं प्रार्थयन्ती पाकं करोमि। श्रीधर मुरारी करुणावारी, श्रीधर। अस्तु, पाकं समाप्तम्। 1 जातम्। एषः किमर्थं न आगतवान्? अहो, परीक्षा कथम् आसीत्? सम्यक् लिखितवान्, किन्तु ते बालकाः पुनः चलनं कृतवन्तः। चिन्ता मास्तु, भगवान् अस्ति। भगवन्तं प्रार्थयतु। भगवान् किं करोति? किमपि न। प्रायः अहम् अपि चलनं करोमि चेत् निश्चयेन प्रथमस्थानं प्राप्नोमि। अहो, तादृशचिन्तनमपि मनसि मा आगच्छेत्। भगवद्गीतायाम् अस्ति किल, अधर्मं धर्ममिति या मन्यते तामसावृता, सर्वार्थान् विपरीतांश्च बुद्धिसा पार्थ तामसा। तामस बुद्धियुक्ताः, दुर्बुद्धियुक्ताः एव अधर्मं धर्ममिति चिन्तयन्ति। वयं तु धर्ममार्गे गच्छामः। धर्ममार्गात् यत्किमपि प्राप्नुमः तत् पर्याप्तम्। किन्तु अधर्मः कदापि न करणीयः। आगच्छतु, खादतु। मम बुभुक्षा एव नास्ति। पुत्रक, भगवद्गीतायां प्रसिद्धश्लोकः अस्ति किल, कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, मा कर्मफलहेतुर्भू मा ते संगोऽस्त्वकर्मणि। भवतः कर्म किं? सम्यक् पठनीयम्। भवान् सम्यक् पठितवान्, परीक्षामपि सम्यक् लिखितवान्। फलं किम् इति किमर्थं चिन्तयति? भगवन्तं प्रार्थयतु। अस्तु। हे कृष्ण, मम साहाय्यं करोतु। अन्यथा शरणं नास्ति, त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन।
रात्रौ निद्रा एव न आगता। यः परीक्षा आसीत् अद्य परीक्षाफलम् आगच्छति। हे कृष्ण, मम पुत्रस्य मार्गदर्शनं करोतु। मातः मातः, सन्तोषेण आगच्छति। किम् अभवत्? अहं प्रथमस्थानं प्राप्तवान्, स्कालर्शिप् अपि जितवान्। उत्तमम् उत्तमम्। कृष्णस्य अनुग्रहेण सर्वं सम्यक् जातम्। किन्तु ये छलनं कुर्वन्ति ते पाठशालामेव न आगन्तुं शक्नुवन्ति। तेषां बहिष्कारं, सस्पेन्शन् जातम्। एवं तत् कथम्? एते बालकाः छलनं कुर्वन्ति इति आचार्यस्य मनसि शङ्का आसीत्। अतः सः अन्तिमक्षणे प्रश्नपत्रं परिवर्तितवान्। किन्तु एते मूढबालकाः पूर्वतनपत्रस्य उत्तराणि लिखितवन्तः। अतः आचार्यः छलनं कुर्वन्ति इति सम्यक् ज्ञातवान्। पश्यतु, भगवान् सर्वदा रक्षति। भगवद्गीतायाम् एषः श्लोकः अपि अस्ति किल? मच्चित्ते सर्वदुर्गाणि मत्प्रसादात् तरिष्यति। कृष्णस्य कारुण्येन पर्वतमिव कष्टमपि तृणवत् उड्डयते। आम्, भगवतः अर्पणं कुर्मः चेत् सः सर्वं साहाय्यं करोति। एतदपि अस्ति किल भगवद्गीतायां, परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। सर्वं कृष्णार्पणम्। धन्यवादः।